ವೆಂಕಟೇಶಾಚಾರ್ ಶ್ರೀರಂಗಂ ಅವರಲ್ಲಿ ಅಧ್ಯಯನವನ್ನು ಮಾಡ್ತಾ ಇರುವಂತಹ ಬಾಲಾಜಿ ಎಂಬುವ ವಿದ್ಯಾರ್ಥಿ ನ್ಯಾಯಾಮೃತದ ಅನುವಾದವನ್ನು ಪ್ರಾರಂಭ ಮಾಡ್ತಾರೆ. मूकोऽपि यत्प्रसादेन मुकुन्दशयनायते राजराजायते रिक्तः राघवेन्द्रं तमाश्रये विद्यायां विबुधाचार्यं वेदज्ञानाब्धिचन्दिरं दुर्मतध्वान्तमार्तण्डं सत्यध्यानगुरुं भजे. न्यायामृतग्रन्थे अखण्डार्थवादे अखण्डार्थरक्षणभङ्गप्रकरणमधिकृत्य विवक्ष्यामि. तत्र अखण्डार्थलक्षणनिराकरणात् पूर्वम् अखण्डार्थत्वं नाम किम्, अद्वैतीनाम् अभिमतं किमस्ति अत्र इति चिन्तनीयं. यतोहि आवयोः मध्ये अयं मुख्यः वाक्यार्थः भवति. अखण्डार्थत्वं नाम किं, वेदान्तानाम् अखण्डार्थत्वम् अस्ति वा नास्ति वा इत्यत्रैव महान् विचारः प्रचलति. तस्मात् तेषाम् अभिप्रायः कः इत्युक्ते, ते शब्दात् साक्षात्कारो भवति, प्रत्यक्षज्ञानं भवति शब्दादेव इति तेषां मतमस्ति. इत्युक्ते सोऽयं देवदत्तः इति एकं वाक्यं स्वीकुर्मः. अस्माद् वाक्यात् प्रत्यक्षात्मकं ज्ञानमेव जायते, शाब्दबोधत्वं नैव निराक्रियते, प्रत्यक्षत्वमपि अस्ति इति वदन्ति. तत्र इन्द्रियजन्यत्वं खलु प्रत्यक्षज्ञानं प्रति प्रयोजकम्. इन्द्रियजन्यत्वम् अस्ति चेदेव तज्ज्ञानं प्रत्यक्षमिति व्यवहर्तुं शक्यते. भवद्भिः वाक्याज्जायमानस्य बोधस्य प्रत्यक्षत्वं कथं वक्तुं शक्यते इति चेत्, तत्र इन्द्रियजन्यत्वं प्रत्यक्षज्ञानगतप्रत्यक्षत्वं प्रति इन्द्रियजन्यत्वं न प्रयोजकं. तर्हि किं तत्र प्रयोजकम् इत्युक्ते, योग्यवर्तमानविषयकत्वे सति प्रमाणचैतन्याभिन्नविषयावच्छिन्नचैतन्यं यत्र भवति तज्ज्ञानं प्रत्यक्षम् इति उच्यते. सोऽयं देवदत्तः अथवा अन्यत् किमपि वाक्यं स्वीकुर्मः, तत् सर्वत्रापि अयमंशः वर्तते चेत् इदं ज्ञानं प्रत्यक्षं भवति इति. उदाहरणार्थम् इदं यथा मनसि आरूढं भवति तदर्थं ते एकम् उदाहरणं प्रदर्शयन्ति. इदानीं पश्यन्तु, पर्वतो वह्निमान् इति ज्ञानं भवति अस्माकम्. इदं ज्ञानं किम् इति उच्यते, अनुमित्यात्मकं ज्ञानमिति अस्माभिः उच्यते. परन्तु ते वदन्ति अत्र पर्वतांशावच्छेदेन इदं ज्ञानं प्रत्यक्षमिति. पर्वतं किम् अनुमित्या गृह्यते वा? नास्ति, पर्वतस्य प्रत्यक्षमेव भवति. तस्मात् विषये तत्र भारः वर्तते तेषां मतानुसारेण. तस्मात् विषयं यदि प्रत्यक्षयोग्यं तद्विषयकं ज्ञानं प्रत्यक्षमेव भवति इति तेषाम् आशयः अस्ति. तद्विस्तरेण शाब्दप्रत्यक्षभङ्गे खण्डितमस्ति. अपरः मुख्यः विषयः वर्तते, शब्दात् जायमानः यः बोधः सः निर्विकल्पकबोधः इत्यपि वदन्ति. इदं निर्विकल्पकज्ञानम् नैयायिकैरपि न स्वीकृतं. ते प्रत्यक्षमेव निर्विकल्पकं भवति इति वदन्ति. निर्विकल्पकसविकल्पकभेदात् प्रत्यक्षमेव द्विविधम् इति वदन्ति. परन्तु अयम् अद्वैतवादी किं वदति, शब्दात् जायमानोऽपि बोधः निर्विकल्पकबोधः भवति इति वदन्ति. इत्युक्ते नाम वाक्यात् यः वाक्यार्थबोधः भवति सः संसर्गविषयकः एव. यतोहि पदार्थाः अस्माभिः ज्ञातपूर्वाः एव, ते वाक्येन न ज्ञायन्ते. परन्तु तयोः मध्ये अथवा तेषां मध्ये यः मितः संसर्गः वर्तते स एव संसर्गः वाक्यात् विषयीक्रियते. तस्मात् तादृशसंसर्ग अगोचरप्रमाजनकत्वं वाक्यानां वर्तते अस्ति इति अद्वैतीनां मतं.
इदं बहु व्याहतं भवति। यतोहि वाक्यार्थः शाब्दबोधः इत्युक्ते एव संसर्गविषयकज्ञानं, परन्तु संसर्ग अविषयकवाक्यार्थबोधः भवति इति ते वदन्ति। तद्वाक्यार्थबोधः एव नास्ति वस्तुतः, परन्तु भवति इति ते वदन्ति। तत् कथमिति पश्यामः। कथमित्युक्ते इदानीम् इदं नैयायिकेन वा अस्माभिर्वा प्रष्टुं शक्यते, कथं भोः संसर्गः एव न विषयीकृतश्चेत् कथं शाब्दबोधः भवितुमर्हति इति। तत्र सः पृच्छति अस्मान् प्रति, वाक्यजन्यज्ञानविषयत्वं यत्र तत्र पदार्थसंसर्गत्वं भवितव्यम् इति खलु भवन्तः पृच्छन्ति मां प्रति। तर्हि वाक्यजन्यज्ञानविषयत्वं प्रति पदार्थसंसर्गत्वं तन्त्रम् इति वक्तव्यं, प्रयोजकम् इति वक्तव्यं। यद्येवम् उच्यते तर्हि अनभिमतपदार्थसंसर्गोऽपि वाक्यात् भवितुमर्हति। सैन्धवमानय इति अहं वदामि, भोजनकाले सैन्धवमानय इति अहं वदामि, तर्हि अश्वमानय इत्यपि वाक्यार्थबोधः सैन्धवमानय इति भोजनप्रकरणे पठिताद्वाक्यात् जायेत, परन्तु तथा न भवति। तस्मात् किं वक्तव्यं, तात्पर्यविषयीभूतः यः पदार्थसंसर्गः, पदार्थसंसर्गत्वं यत्र तत्रैव वाक्यजन्यज्ञानविषयत्वम् इति वक्तव्यम्। एतावत्पर्यन्तं बृहत्तरं लक्षणं किमर्थं, यत् तात्पर्यविषयीभूतं तदेव वाक्यजन्यज्ञानविषयं। यः तात्पर्यविषयीभूतः स एव वाक्यजन्यज्ञानविषयः इति लाघवाद् वक्तुं शक्यते खलु। यतोहि तत्र सैन्धवमानय इत्यत्र लवनमानय इति यः वाक्यार्थबोधः तात्पर्यविषयीभूतः स एव वाक्यजन्यज्ञानविषयः इति उच्यते। तस्मादस्य कोऽपि दोषो नास्ति। तथा च तात्पर्यविषयत्वं यत्र अस्ति तदेव वाक्यजन्यज्ञानविषयमिति जातम्। इदानीं मम तात्पर्यं स्वरूपमात्रे वर्तते, संसर्गे नास्ति चेत् तर्हि इदं ज्ञानं इदं वाक्यं संसर्ग अविषयकबोधजनकं भवेत्। वाक्यजन्यज्ञानविषयत्वे तात्पर्यविषयत्वमेव तन्त्रम् इत्युक्तं। तस्मात् वाक्यादपि निर्विकल्पकः बोधः भवति इति तेषाम् आशयः वर्तते। तत् इतोपि किञ्चित् अग्रे चिन्तनीयं। किमर्थम् इत्युक्ते इदानीं तत्रापि मुख्यतया कुत्र निर्विकल्पकबोधं ते अङ्गीकुर्वन्ति इत्युक्ते वाक्यत्वावच्छिन्नेन जायमानं ज्ञानं प्रति निर्विकल्पकत्वं ते न वदन्ति। वाक्यानि सन्ति, सकण्डार्थवाक्यान्यपि वर्तन्ते। अयं घटः घटं पश्य, माता गृहमागता इत्यादि वाक्यानां सर्वेषामपि तत्र सकण्डार्थत्वम् अङ्गीक्रियते। सकण्डार्थत्वमेव नास्ति इति न, अखण्डार्थत्वमपि वर्तते इति तेषां मतं। तद् अखण्डार्थत्वं कुत्र वर्तते इत्युक्ते लक्षणवाक्येषु वर्तते इति वदति। इदानीम् अहं पृच्छामि, पश्यन्तु, कः देवदत्तः इति पृच्छामि। तर्हि यः देवदत्तं जानाति सः किं ब्रूयात्, छत्री कुण्डली रक्तवासस्वी देवदत्तः इति लक्षणाभिमुखेन देवदत्तं ज्ञापयति। तत्र पश्यन्तु, प्रश्नः कः आसीत्, कः देवदत्तः इति देवदत्तस्य स्वरूपमात्रे प्रश्नः। परन्तु वक्ता किम् उक्तवान्, छत्री कुण्डली रक्तवासस्वी इति लक्षणान्यपि उक्तवान्। तद् अनपेक्षितं, प्रश्नोत्तरयोः वैयधिकरण्यं भवति इति। इत्युक्ते प्रश्नः कदा भवति, संशयः भवति चेदेव खलु प्रश्नः जायते। प्रश्नः नाम संशयस्य अभिमुखीकरणमेव प्रश्नः इति उच्यते। तर्हि संशयधर्मी यः भवति तन्मात्रविषयकत्वे प्रश्नस्य तद्विषयकमेव उत्तरमपि भवेत्, परन्तु लक्षणविशिष्टतया तस्य बोधः नैव अपेक्षितः। तस्मात् वैयधिकरण्यं भवति इति कृत्वा किं भवति, इदं वाक्यं एतादृशविशेषणविशिष्टस्य पदार्थस्य बोधं न जनयति, अपि तु शुद्धस्य बोधं जनयति, देवदत्तमात्रस्य बोधं जनयति इति अद्वैतिनः वदन्ति। तत्र तर्हि अस्माद्वाक्यात् छत्रत्वकुण्डलत्वरक्तवासरूप वासांसिरूप पदार्थवैशिष्ट्यं देवदत्ते न भासते वा इत्युक्ते भासते। तत् कथम् इत्युक्ते शक्तिवृत्त्या प्राथमिकः बोधः भवति, द्वारीभूतः बोधः भवति। तत्र शक्तिवशात् यः अर्थः अस्माद्वाक्याद् अवगतः सः तदनन्तरम् एकं क्षणं चिन्तयति, मया स्वरूपमात्रे प्रश्नः कृतः, सः अन्यदुत्तरं वदति,
तर्हि वक्तुः अत्र तात्पर्यं नास्ति इति तात्पर्यानुपपत्तिम् अनुसन्दधानः सः किं करोति, लक्षणां स्वीकरोति। अस्य वाक्यस्य प्रातिपदिकार्थमात्रे तात्पर्यं, देवदत्त इति प्रातिपदिकमात्रे तात्पर्यं, यतोहि पदे तात्पर्यम् इति न, देवदत्तः इति पदं, देवदत्त इति प्रातिपदिकं, देवदत्तः इति सुप्रत्ययस्यापि तत्र योगे विशिष्टार्थः प्रतीयेत। तस्मात् प्रातिपदिकमात्रे अस्य तात्पर्यम् इति एवं रीत्या लक्षणां स्वीकृत्य स्वरूपमात्रबोधम् इच्छन्ति अद्वैतिनः। इदमेव तेषां कान्सेप्ट् अस्ति। अखण्डार्थवादे इदमेव तेषाम् अभिप्रायः। इदं खण्डयितुम् आरभन्ते व्यासतीर्थाः। अत्र तेषां क्रमः एवमस्ति, तैः क्रमः एवम् उक्तः, वेदान्तवाक्यं द्विविधम्, एकं पदार्थनिष्ठम् अपरं वाक्यार्थनिष्ठम् इति। तत्र पदार्थनिष्ठं वाक्यमपि द्विविधम्, एकं तत्पदार्थनिष्ठम् अपरं त्वंपदार्थनिष्ठं। तत्र तत्पदार्थनिष्ठं वाक्यं सत्यं ज्ञानम् अनन्तं ब्रह्म इत्यादि वाक्यं, त्वंपदार्थनिष्ठं वाक्यं भवति योऽयं विज्ञानमयः पुरुषः इत्यादि जीवबोधकानि वाक्यानि। वाक्यार्थनिष्ठमपि वाक्यं भवति, वाक्यार्थो नाम ऐक्यं, तादृश ऐक्यबोधकान्यपि वाक्यानि वर्तन्ते, तत्त्वमसि इत्यादीनि। तथा च एवं विभागः प्रदर्शितः। एतादृशवाक्यद्वयमपि अखण्डार्थनिष्ठम् इति सः अभिप्रेति। तत्र अखण्डार्थत्वं नाम किं, प्रथमतः तल्लक्षणं वक्तव्यम्, अनन्तरं तत्र प्रमाणप्रश्नः। यतोहि यः वस्तुं बोधयति अन्यं प्रति अज्ञातवस्तुं, सः प्रथमतः एतादृशलक्षणविशिष्टं वस्तु अस्ति इति प्रथमतः बोधयति। तदनन्तरं तं ज्ञात्वा सः पुरुषः पृच्छति अत्र किं प्रमाणं, यतोहि अज्ञाते वस्तुनि प्रमाणं विना प्रमितिर्न भवति। तस्मात् प्रथमं लक्षणप्रश्नः अनन्तरं प्रमाणप्रश्नः। तस्मात् प्रथमं लक्षणं किम् इति पृच्छन्ति। अखण्डार्थत्वं नाम किं, तन्मुखादेव क्रमेण लक्षणानि स्वीकृत्य तत् अयुक्तत्वं वा युक्तत्वं वा विचार्य अग्रे समीचीनं लक्षणमेकम् उक्त्वा तदभिप्रेतं लक्षणम् उक्त्वा तत्त्वप्रदीपिकाकारैः यल्लक्षणमुक्तमस्ति तल्लक्षणमुक्त्वा तत् खण्डयन्ति। तत्र अखण्डार्थत्वं नाम यदि निर्भेदार्थनिष्ठत्वम् इति स्वीक्रियते, तत्र निर्भेदार्थनिष्ठत्वं नाम कोऽर्थः, भेदाभावविशिष्टः अथवा भेदाभाव उपलक्षितः इत्यर्थः। निर्भेदः नाम भेदाभावः, भेदाभावविशिष्टो वा भेदाभाव उपलक्षितो वा। विशिष्टश्चेत् तत्र विशेषणं तावत् कार्य अन्वयीसद्व्यावर्तकम्, उपलक्षणं चेत् कार्य अनन्वयीसद्व्यावर्तकम्। यथा काकवद्देवदत्तगृहम् इत्यत्र काकः कार्य अनन्वयी, व्यावर्तनीयं यत् गृहं तत्र अनन्वयी, तथापि उपलक्षणं भवति इति। तद्वत् निर्भेदार्थनिष्ठत्वं नाम भेदाभावविशिष्टत्वं वा भेदाभाव उपलक्षितत्वं वा इति प्रश्नं कृत्वा यत्किमपि स्वीकरोतु, निर्भेदार्थनिष्ठत्वं नाम भेदाभावविशिष्टत्वम् अथवा भेदाभाव उपलक्षितत्वम् इति स्वीक्रियते चेदपि उभयोः शब्दबोध्यत्वम् अस्ति वा न वा इति पृच्छन्ति व्यासतीर्थाः। इत्युक्ते अखण्डार्थत्वम् इति लक्षणमुक्तं तत् शब्देन ज्ञायते वा न वा, सत्यज्ञानादिवाक्येन तद् ज्ञायते वा न वा। यदि शब्दबोध्यत्वम् अस्ति अखण्डार्थत्वस्य इति स्वीकृतं चेत् तर्हि तत् सकण्डार्थमेव भवति। कुतः इत्युक्ते निर्घटं भूतलमिति वाक्यमस्ति। अत्र निर्घटं भूतलमित्यत्र घटाभावप्रकारकज्ञानं जायते अनेन वाक्येन। तर्हि भेदाभावविशिष्टं ब्रह्म इति वाक्यात् भेदाभावप्रकारकबोधः भवति खलु, तर्हि तत् सकण्डार्थमेव। तयोः वैशिष्ट्यं यत्र प्रकारविशेष्यभावः वर्तते तत्र अवश्यं वैशिष्ट्यम् अवगाहते एव ज्ञानं। तथा च एतादृशलक्षणस्य शब्दबोध्यत्वे अभिप्रेते तस्य वाक्यस्य सकण्डार्थत्वमेव। नास्ति, अस्माभिः स्वरूपमात्रं तत् अखण्डार्थत्वं नाम निर्भेदार्थनिष्ठत्वं भेदाभाववैशिष्ट्यं वा भेदाभाव उपलक्षणत्वम् उपलक्षितत्वं वा स्वरूपतः वर्तते, परन्तु तद् शब्दबोध्यं न इत्युक्तं चेत् तर्हि स्वरूपतः ब्रह्म भेदाभावविशिष्टमेव अथवा भेदाभाव उपलक्षितं वा। परन्तु स्वरूपतः विद्यमानस्यापि यः सर्वज्ञः सर्ववित् इत्यादि वाक्यैः विशिष्टतया बोधः भवति ब्रह्मणः।
परन्तु ब्रह्मस्वरूपतः निर्विशेषं बोधस्तु विशिष्टबोधः भवति यः सर्वज्ञः सर्ववित् इत्यादि वाक्येन ब्रह्मस्वरूपतः निर्विशेषमेव अस्माद्वाक्यादपि अखण्डार्थत्वम् अस्य वाक्यस्यापि अखण्डार्थत्वं स्यात् कुतः इत्युक्ते स्वरूपतः विद्यमानं शब्द अबोध्यमित्युक्तं तर्हि यः सर्वज्ञः सर्ववित् इति वाक्येनापि स्वरूपतः विद्यमानस्य प्रतिपादनं न क्रियते ब्रह्मणः बोधः भवति तर्हि इदमपि वाक्यम् अखण्डार्थं स्यात् इति आपत्तिः प्रदर्शिता तर्हि अस्तु एवम् अस्माभिः नोच्यते निर्भेदार्थनिष्ठत्वं वा किं भेदाभाव उपलक्षितत्वं वा भेदाभावविशिष्टत्वं वा इति न स्वीक्रियते किन्तु अपर्यायशब्दानां प्रातिपदिकार्थमात्रपर्यवसायित्वम् इति लक्षणम् इदं समीचीनलक्षणस्य ईषत् समीपवर्ति लक्षणम् अपर्यायशब्दानां प्रातिपदिकार्थमात्रपर्यवसायित्वम् इति लक्षणम् उच्यते एवं लक्षणम् उक्तं चेदपि किं भवति शीतोष्णस्पर्शवन्तौ पयःपावकौ इति वाक्ये यतोहि इदानीम् अखण्डार्थत्वलक्षणस्य खण्डनं क्रियते लक्षणखण्डनं नाम किम् अधिकं भवितुमर्हति अतिव्याप्तिर्वा अव्याप्तिर्वा इतोपि अधिकमधिकं चेत् चक्रकम् अनवस्था किमपि वक्तुं शक्यते तावदेव अतिव्याप्तिरव्याप्तिश्च असम्भवः इति त्रयं प्रधानतया स्वीक्रियते अतिव्याप्तिः प्रधानतया भवति तथा च शीतोष्णस्पर्शवन्तौ पयःपावकौ इति इदं लक्षणवाक्यमेव यतोहि शीतस्पर्शवत्यः आपः उष्णस्पर्शवान् अग्निः तस्मात् शीतोष्णस्पर्शवन्तौ पयःपावकौ इति लक्षणवाक्ये इदम् अपर्यायशब्दानां प्रातिपदिकार्थमात्रपर्यवसायित्वम् इति लक्षणम् आगतं परन्तु तद् अलक्ष्यं किमर्थम् अलक्ष्यम् इत्युक्ते पश्यन्तु इदं वाक्यं प्रातिपदिकार्थमात्रपर्यवसायित्वम् अस्य अस्ति अत्र पर्यवसायित्वं नाम शाब्दबोधः तत्र विरामं प्राप्नोति इत्यर्थः पर्यवसायित्वं नाम शाब्दबोधस्य तत्र विरामः इत्यर्थः तथा च अत्र प्रातिपदिकद्वयं वर्तते तस्मात् इदम् अलक्ष्यं भवति प्रातिपदिकद्वयसद्भावे इदम् अलक्ष्यं किमर्थमित्युक्ते अखण्डार्थत्वं नाम किं वस्तुतः तस्य अभिप्रेतं धर्मधर्मिभावः नास्ति धर्मिणमेव बोधयति इत्येव अभिप्रायः यदि धर्मधर्मिभावमेव न सहनं करोति तद् अखण्डार्थत्वं तर्हि धर्मिभेदं कथं सहते धर्मधर्मिणोः मध्ये यः भेदः तदपेक्षया इतोपि गौरवं भवति धर्मिणोः मध्ये भेदः स्यात् तस्मात् शीतोष्णस्पर्शवन्तौ पयःपावकौ इति यद्वाक्यं तद्वाक्यं धर्मिद्वयविशिष्टं वाक्यं नाम अनेन वाक्येन यः बोधः भवति तत्र विशेष्यद्वयं प्रकारद्वयं भवति तस्मात् इदं वाक्यं धर्मिभेदबोधकमपि भवति तस्मात् इदम् अलक्ष्यं परन्तु अपर्यायशब्दानां शीतोष्णस्पर्शवन्तौ पयःपावकौ इत्यत्र अपर्यायशब्दाः एव सन्ति अपर्यायशब्दानां प्रातिपदिकार्थमात्रपर्यवसायित्वं प्रातिपदिकार्थपर्यन्तं शाब्दबोधस्य गमनम् अस्त्येव तथा च इदं लक्षणम् एतादृश अलक्ष्ये वाक्ये समन्वयं प्राप्नोति तस्मात् इदमपि अतिव्याप्तम् एतद् वक्तुं न शक्यते तर्हि एकविशेष्यमात्रपरत्वम् अखण्डार्थत्वम् इति वक्तुं शक्यते वा इत्युक्ते तदपि वक्तुं न शक्यते कुतः तत्र दोषद्वयं प्रदर्शयन्ति दोषद्वयं किम् इत्युक्ते नीलमुत्पलमिति वाक्यमस्ति नीलमुत्पलमिति वाक्यं लक्षणवाक्यं नास्ति यतोहि नैल्यं मशीखण्डादिष्वपि वर्तते तस्मात् नैल्यम् उत्पलस्य इदं नास्ति लक्षणं नास्ति तत् केवलं सः धर्मः परन्तु अस्मिन् वाक्ये एकविशेष्यपरत्वमस्ति अस्माद्वाक्याद् यः बोधः भवति तत्र विशेष्यम् एकमेव भवति ज्ञाने तस्मात् एकविशेष्यमात्रपरत्वम् अखण्डार्थत्वम् इत्युक्तं चेत् नीलमुत्पलमिति वाक्याद् यः बोधः भवति सः बोधः अखण्डार्थबोधः इति वक्तव्यं तत्तु वक्तुं न शक्यते नीलमुत्पलमिति वाक्यम् अलक्ष्यभूतम् अत्र अतिव्याप्तिर्भवति इष्टापत्तिरपि भवति किमित्युक्ते अस्माकं मतानुसारेण ब्रह्मणः अनन्तगुणपूर्णत्वम् उच्यते अनन्तगुणानां विशेष्यभूतः ब्रह्म एक एव तर्हि एकविशेष्यमात्रपरत्वरूपम् अखण्डार्थत्वम् इति स्वीक्रियते तदखण्डार्थत्वम् अस्माकम् इष्टमेव तत्र हानिरेव नास्ति तस्मात् एकविशेष्यमात्रपरत्वमपि वक्तुं न शक्यते तर्हि अन्ततो गत्वा किं वक्तव्यम् इत्युक्ते अपर्यायशब्दानां
पदार्थसंसर्गप्रमा अजनकत्वं पदार्थसंसर्गप्रमा अजनकत्वमेव अखण्डार्थत्वम् इति वक्तव्यं। संसर्गागोचरप्रमाजनकत्वं संसर्गगोचरप्रमा अजनकत्वं वा संसर्ग अगोचरप्रमाजनकत्वं वा उभयमेकमेव इति वक्तव्यम्। अथवा प्रातिपदिकार्थमात्रपर्यवसायित्वं वा अखण्डार्थत्वम् इति वक्तव्यं। संसर्गासङ्गि सम्यग्दि हेतुताया गिरामयम् इत्यादि कारिकयापि स एव अर्थः उच्यते। अत्र संसर्गागोचरप्रमाजनकत्वम् इत्येव उक्तं चेत् तादृशनिर्विकल्पकज्ञानजनके इन्द्रिये अतिव्याप्तिर्भवति। यतोहि निर्विकल्पकज्ञानम् इन्द्रियेणेव जायते, तस्मात् तत्र अतिव्याप्तिर्भवति। तस्मात् किं वक्तव्यं, शब्दानां संसर्ग अजनकत्वं संसर्गप्रमा अजनकत्वम् इति वक्तव्यं। शब्दानाम् इति विशेषणं निवेश्यं तत्र, नो चेत् इन्द्रिय अतिव्याप्तिः। तत्रापि शब्दानां संसर्गप्रमा अजनकत्वम् इति किमर्थं वक्तव्यं, केवलं शब्दस्य संसर्गप्रमा अजनकत्वमेव अखण्डार्थत्वम् इति वक्तुं शक्यते खलु इति प्रश्नश्चेत् तत्र वदन्ति, यदि शब्दस्यैव भवद्भिः संसर्ग अगोचरप्रमाजनकत्वम् इति लक्षणम् उच्यते अखण्डार्थत्वस्य, तर्हि पश्यन्तु दवकदिरपलाशाः इति समस्तमेकं पदं द्वन्द्वसमासयुक्तं पदमस्ति। अत्र अनेक प्रातिपदिकार्थाः वर्तन्ते। दवः कदिरः पलाशः इति प्रातिपदिकार्थबाहुल्यं वर्तते। प्रातिपदिकस्यापि बाहुल्यं प्रातिपदिकार्थस्यापि बाहुल्यं। तथा च अस्य वाक्यस्य एतादृश बोधजनकत्वं स्यात्। कुतः, शब्दस्य संसर्ग प्रमा अजनकत्वम्, अस्य शब्दस्य संसर्गप्रमा अजनकत्वम् अस्ति। दवकदिरपलाशः इत्यत्र कः संसर्गः भवेत्, संसर्गः कोऽपि न ज्ञायते, परस्परं संसर्गः न ज्ञायते। तस्मात् अस्मिन् वाक्ये अतिव्याप्तिर्भवति इति कृत्वा शब्दानाम् इति बहुवचनं वक्तव्यं। शब्दस्य संसर्गागोचरप्रमाजनकत्वम् इति न वक्तव्यं, शब्दानां संसर्गागोचरप्रमाजनकत्वमेव अखण्डार्थत्वम् इति वक्तव्यं भवति इति केचन व्याख्यानं कुर्वन्ति। श्रीनिवासतीर्थाः तद् मन्दमिति खण्डयन्ति, तन्न समीचीनमिति। कुतः इत्युक्ते द्वन्द्वसमासः चार्ते द्वन्द्वः इति सूत्रेण विहितो वर्तते। चार्थः चकारस्य अर्थाः बहवः सन्ति, तत्र चकारस्य एकः अर्थः इतरेतरयोगः, योगः नाम कः, संसर्गः एव। तर्हि दवकदिरपलाशः इति वाक्येपि संसर्गः ज्ञायते एव। केचन किम् उक्तवन्तः, संसर्गः अस्माद्वाक्यात् न ज्ञायते, तस्मात् अत्र अतिव्याप्तिर्भवति, तद्वारणार्थमेव किं वक्तव्यं, शब्दानाम् इति बहुवचनं वक्तव्यम् इति केचन व्याख्यानं कृतवन्तः। तन्न समीचीनं, यतोहि चार्ते द्वन्द्वः, तस्मात् इतरेतरयोगार्थे द्वन्द्वसमासो वर्तते। तत्र इतरेतरयोगो नाम संसर्गः एव। तर्हि द्वन्द्वसमासात् संसर्गः व्याख्यानं कर्तव्यम् इत्युक्ते श्रीनिवासतीर्थाः सम्प्रदायागतं वदन्ति। किमित्युक्ते पङ्कजमानय इति एकं वाक्यमस्ति। तद्वाक्यघटकपङ्कजपदे अतिव्याप्तिं वर्णयन्ति। कथमित्युक्ते पङ्कजमानय इति वाक्यं, तत्र पङ्कजम् इति पदं स्वीकुर्मः। तस्य पङ्कजपदस्य प्रकृतवाक्यार्थगोचरप्रमा अजनकत्वम् अस्ति, अथवा प्रकृतवाक्यार्थ अगोचरप्रमाजनकत्वम् अस्ति। प्रमा नाम अनुभवः, तदस्ति। कथम् इत्युक्ते पङ्कजपदं यौगिकपदानां वाक्यरूपत्वमस्ति। पङ्कजनि कर्तृत्वम् इत्यर्थः स्वीक्रियते। यौगिकपदानां वाक्यरूपत्वमस्ति इति कृत्वा तेषाम् अनुभवजनकत्वमस्ति। पदस्य अनुभवजनकत्वं नास्ति। पदं केवलं पदार्थं स्मारयति। पदज्ञानेन पदार्थस्य उपस्थितिर्भवति, पदार्थस्मृतिर्भवति, परन्तु पदार्थस्य अनुभवः न भवति। तर्हि कथमिदं पङ्कजपदे अतिव्याप्तिः कथं वक्तुं शक्यते? लक्षणमुक्तं शब्दानां संसर्ग अगोचरप्रमाजनकत्वम् इति। तत्र संसर्ग अगोचरप्रमाजनकत्वं पङ्कजपदे केचन केचित्तु मतानुसारेण व्याख्यानं क्रियते चेदपि किञ्चित् स्वरसमिव भाति। श्रीनिवासतीर्थैः सम्प्रदायपक्षः यः उक्तः अस्ति तत्र स्वारस्यमेव नास्ति। कुतः इति शङ्का स्यात्। कुतः इत्युक्ते पङ्कजम् इति पदस्य अनुभवजनकत्वमेव नास्ति खलु इति चेत् नास्ति। तद् वाक्यरूपं यौगिकपदानां वाक्यरूपत्वमस्ति, तस्मात् तस्य अनुभवजनकत्वमस्ति। प्रकृतवाक्यार्थ अगोचरप्रमाजनकत्वम् आगतं।
अस्माकं प्रकृतः यः वाक्यार्थः पङ्कजमानय इत्यत्र पङ्कजकर्मकमानयनम् इति यः वाक्यार्थः तदगोचरप्रमाजनकत्वम् अनुभवजनकत्वं पङ्कजपदे आगतं तत्र अतिव्याप्तिरस्ति अस्य लक्षणस्य इति कृत्वा किं वक्तव्यम् इत्युक्ते लक्षणम् एवं वक्तव्यम् अपर्यायशब्दानां संसर्गागोचरप्रमाजनकत्वम् इति एवं रीत्या समग्रं लक्षणम् उच्यते चेत् तत्र अतिव्याप्तिर्न भवति इति तत्र अपर्यायशब्दानाम् इत्यपि अपेक्षते कुतः इत्युक्ते घटः कलशः इति वाक्यादपि संसर्गागोचरप्रमाजनकत्वम् अस्ति घटः कलशः इत्युच्यते तत्र परस्परं सम्बन्धः न ज्ञायते अस्माद्वाक्यात् तस्यापि वाक्यस्य अखण्डार्थबोधकत्वं स्यात् तद् न इष्टं तस्मात् तद्वारणायापि अपर्यायशब्दानाम् इति वक्तव्यम् अपर्यायशब्दानां संसर्ग अगोचरप्रमाजनकत्वं तत्र प्रमा इत्यपि वक्तव्यं ज्ञानजनकत्वम् इत्येव उक्तं चेत् गौरश्वः घटः इति वाक्यादपि अस्य वाक्यस्यापि अखण्डार्थबोधकत्वं स्यात् अखण्डार्थनिष्ठत्वं स्यात् अत्र सर्वत्रापि प्रकरणे निष्ठत्वम् इति व्यवह्रियते निष्ठत्वं नाम प्रतिपादकत्वम् इत्यर्थः अथवा वाच्यतासम्बन्धेन वृत्तित्वम् इत्येव अर्थः तथा च प्रमा इति पदं नोच्यते चेत् गौरश्वः घटः इत्यस्माद् वाक्यात् पदार्थानां स्मृतिर्जायते स्मृतिरपि ज्ञानमेव नैयायिकमतानुसारेण ज्ञानं द्विविधं स्मृतिः अनुभवश्च तत्र स्मृतिरूपं ज्ञानं स्वीकृत्य लक्ष्यस्यापि वाक्यस्य अखण्डार्थत्वम् अखण्डार्थनिष्ठत्वं स्यात् तन्न इष्टं तस्मात् तद्वारणाय प्रमाजनकत्वम् इति वक्तव्यं प्रमा इति पदस्य निवेशः अपेक्षते इति तस्मात् प्रातिपदिकार्थमात्रपर्यवसायित्वं वा अपर्यायशब्दानां संसर्ग अगोचरप्रमाजनकत्वं वा अखण्डार्थत्वम् इति लक्षणम् उक्तम् एतावत्पर्यन्तं तेषां लक्षणानुवादः तत्र दलकृत्यं जातम् इदानीम् अस्य खण्डनं किम् इत्युक्ते व्यासतीर्थः क्रमेण तत्र मध्ये अनुमानमपि उक्तमस्ति लक्षणम् उक्त्वा अनुमानम् अत्रैव प्रकरणे उक्तं परन्तु खण्डनं द्वितीयतृतीयप्रकरणेषु क्रियते अत्र लक्षणस्य खण्डनं कथं क्रियते इत्युक्ते आद्यलक्षणे अपर्यायशब्दानां संसर्ग अगोचरप्रमाजनकत्वम् इति यदुक्तं तल्लक्षणे भवद्भिः संसर्ग अगोचरत्वम् इति उक्तं खलु तत्र संसर्गपदेन संसर्गमात्रस्य विवक्षायां सत्याम् अप्राप्तयोः प्राप्तिः संयोगः इति वाक्यस्यापि अखण्डार्थत्वं स्यात् कथम् इत्युक्ते कः संयोगः इति संयोगस्य लक्षणं पृच्छति कश्चित् तं प्रति उच्यते अप्राप्तयोः प्राप्तिः संयोगः इति मया लक्षणम् उच्यते तर्हि अत्र लक्षणवाक्ये इदं लक्षणवाक्यं लक्षणवाक्यत्वात् किं भवति इदम् अखण्डार्थनिष्ठमेव परन्तु तत्र संसर्ग अगोचरप्रमाजनकत्वं नास्ति लक्षणवाक्यमस्ति अखण्डार्थनिष्ठं तस्मात् परन्तु संसर्ग अगोचरप्रमाजनकत्वं नास्ति संसर्गगोचरप्रमाजनकत्वमेव अस्ति कथम् इत्युक्ते तत्र अप्राप्तयोः प्राप्तिः संयोगः इत्युक्तं स्वरूपमात्रबोधः अङ्गीक्रियते चेदपि संयोगस्वरूपस्य बोधः भवति संयोगस्तु संसर्गः एव तस्मात् संसर्ग अगोचरप्रमाजनकत्वम् इत्यत्र संसर्गपदेन संसर्गमात्रोक्तौ अत्र अप्राप्तयोः प्राप्तिः संयोगः इत्यस्मिन् वाक्ये अतिव्याप्तिर्भवति न अस्माभिः तन्न तथा नोच्यते पदस्मारितार्थसंसर्गागोचरत्वम् इति उच्यते पदस्मारितत्वांशस्यापि तत्र निवेशः क्रियते इत्युक्ते तर्हि विषम्भुङ्क्ष्व इति आप्तेनोक्ते वाक्ये अतिव्याप्तिः स्यात् कथम् इत्युक्ते तत्र विषम्भुङ्क्ष्व इत्यस्ति तत् श्रुत्वा कोऽपि विषं पानं करोति वा विषपानं नैव करोति तस्मात् अस्माद् वाक्यात् पदस्मारितपदार्थसंसर्ग अगोचरप्रमाजनकत्वम् आगतं लक्षणमस्य वाक्यस्य आगतम् अत्र अखण्डार्थत्वम् अस्य वक्तव्यम् अलक्ष्यं यथावत् पूर्वम् अलक्ष्यमिदं तस्मात् अतिव्याप्तिः कथमित्युक्ते अस्माद् वाक्यात् विषपानं न कोऽपि करोति इति कृत्वा अतिव्याप्तिरुक्ता एतद्वारणार्थं सः किं करोति अत्रापि पदस्मारितपदार्थसंसर्गः वर्तते एव ज्ञानम् अस्ति एव कथमित्युक्ते इदं वाक्यं शास्त्रमूलकमस्ति द्विषदन्नं न भोक्तव्यमिति शास्त्रं वदति तस्मात् तादृशशास्त्रवाक्यस्य यः संसर्गः तादृशसंसर्गबोधजनकत्वम् अस्य वाक्यस्य अस्ति इति सः पुरतः पृष्ठतः आगत्य कनेक्षन् करोति इत्युक्ते शास्त्रवाक्यस्य यः संसर्गः
तादृशसंसर्गप्रमाजनकत्वं विषम्भुङ्क्ष्व इति वाक्यस्य अस्ति इति वदति। तत् कथं वक्तुं शक्यते इत्युक्ते मूलमूलिभावरूपसम्बन्धः अस्ति इति कृत्वा विषदन्नं न भोक्तव्यम् इति शास्त्रम् अनुसृत्यैव आप्तः किं ब्रवीति विषम्भुङ्क्ष्व इति वदति। तस्मात् तद् मूलमूलिभावसम्बन्धसद्भावात् एवं तादृशपदार्थसंसर्गबोधकत्वम् अस्य वाक्यस्य अस्ति इति वक्तुं शक्यते खलु इति चेदपि नैव शक्यते। अस्य शास्त्रमूलत्वमेव नास्ति, युक्तिमूलत्वम् इति व्यासतीर्थाः वदन्ति। कथमित्युक्ते विषम्भुङ्क्ष्व इति वाक्यश्रवणानन्तरं सः यः पुरुषः शृणोति श्रोता सः एवम् अनुमानं करोति। इदं कर्मनिर्णयग्रन्थे आचार्यपादैरेव उक्तमस्ति। अयं पुरुषः प्रसक्तं तत्र अनुमानम् एवं प्रवर्तते। अयं पुरुषः प्रसक्तद्विषदन्नभोजनं दृष्ट्वा मद्विषयककोपवान् आप्तत्वे सति प्रमाणविरुद्धभाषित्वात् इत्यनुमानम् अत्र प्रवर्तते। अनेन अनुमानेन किं सिद्ध्यति? द्विषदन्नं न भोक्तव्यम् इति अर्थात् सिद्ध्यति। तस्मात् इदं शास्त्रमूलकं वाक्यमिति न। तस्मात् मूलमूलिभावः नास्ति, युक्तिमूलत्वमेव वक्तव्यम्। एषः अद्वैती तादृशशास्त्रमूलकत्वात् तादृशपदार्थसंसर्गगोचरत्वम् अस्य वाक्यस्य अस्ति। तस्मात् पदस्मारितपदार्थसंसर्गगोचरत्वम् आगतं खलु इति वक्तुं नैव शक्यते। शास्त्रमूलत्वमेव नास्ति इति अपाकृतं। पुनः अन्तिमा कोटिः अतिव्याप्तिं परिहर्तुं सः किं करोति? प्रतिपिपादयिषितः यः पदार्थसंसर्गः तादृशसंसर्गागोचरप्रमाजनकत्वमेव अखण्डार्थत्वम् अपर्यायशब्दानाम् इति वदति। तत्रापि पश्यन्तु, प्रश्नद्वयं कुर्वन्ति व्यासतीर्थाः। प्रतिपिपादयिषितः यः पदार्थसंसर्गः इत्युक्तं तत्र प्रतिपिपादयिषितत्वं पदार्थे विशेषणं, संसर्गे विशेषणं न। प्रतिपिपादयिषितत्वम् इत्युक्तं तत् स्वरूपेण वा अथवा संसर्गप्रतियोगित्वेन प्रतिपिपादयिषितं वा इति प्रश्नः। स्वरूपेण प्रतिपिपादयिषितम् इत्युक्तं चेत् तत् असङ्गतं। यतोहि यः प्रश्नं करोति प्रश्नस्तु संशयपूर्वकः, अज्ञानपूर्वकः प्रश्नः नास्ति। यस्य संशयः अस्ति, सामान्यज्ञानं धर्मिविषयकं यस्य वर्तते सः एव प्रश्नं करोति। यस्य पदार्थविषयकसामान्यज्ञानमपि नास्ति सः कथं वा प्रश्नं कुर्यात्? तस्मात् सामान्यज्ञानमस्ति, अस्य वाक्यस्य स्वरूपतः प्रश्नयोग्यत्वं नास्ति, प्रतिपिपादयिषितत्वं स्वरूपतः नास्ति। तर्हि संसर्गप्रतियोगित्वेन अस्य प्रतिपिपादयिषितत्वम् इति वक्तव्यं। चन्द्रब्रह्मादीनां सर्वेषामपि स्वरूपेण प्रतिपिपादयिषितत्वं नास्ति इति आगतं। यदि संसर्गप्रतियोगित्वेन अस्माभिः प्रतिपिपादयिषितम् अस्ति इति वदति चेत् तर्हि संसर्गप्रतियोगित्वेन प्रतिपादयितुम् इष्टं परन्तु तत् प्रतिपादनं न भवति इत्युक्तं चेत् तर्हि इदं सौव्याहतिरेव। कुतः इत्युक्ते प्रतिपादयितुम् इष्टम् इत्यस्य तात्पर्यविषयीभूतम् इत्यर्थः आगच्छति तन्मतानुसारेण। तर्हि संसर्गे यदि तात्पर्यमस्ति चेदपि इदं वाक्यं संसर्ग अगोचरप्रमाजनकमिति स्वीक्रियते। तर्हि एतदपेक्षया का स्वव्याहतेः उदाहरणं भवितुमर्हति? तस्मात् इदमपि वक्तुं न शक्यते प्रतिपिपादयिषितपदार्थसंसर्गागोचरप्रमाजनकत्वम् इत्यपि वक्तुं न शक्यते। तर्हि इतोपि एकं दोषं वर्णयन्ति। तत्र पश्यन्तु, कः औपगवः इति वाक्यमस्ति इति प्रश्नं करोति कश्चन। औपगवः कः? उपगोः अपत्यं पुमान् औपगवः। सः कः इति प्रश्नः कृतश्चेत् तत्र किम् उच्यते? पूर्वोक्तरीत्या देवदत्तस्य यथा परिचयं कृतं तद्वत् छत्रीकुण्डली स्थूलकायः अथवा श्यामो दीर्घो लोहिताक्षः औपगवः इति उच्यते। इदमपि लक्षणवाक्यं। तेन अनुमाने हेतुः लक्षणवाक्यत्वादित्येव कृतं। सत्यज्ञानादिवाक्यम् अखण्डार्थनिष्ठं लक्षणवाक्यत्वात् तन्मात्रप्रश्नोत्तरत्वाद्वा इत्येव कृतं। तस्मात् यद्यद् लक्षणवाक्यं तत्सर्वमपि अखण्डार्थमेव भवति। अत्र औपगवप्रश्नवाक्ये यद् उत्तरम् अस्ति दीर्घः लोहिताक्षः औपगवः इत्यत्र लक्षणवाक्यत्वात् अत्र संसर्गे तात्पर्यं नास्ति, स्वरूपे तात्पर्यं वक्तव्यं। स्वरूपमपि कीदृशं? संसृष्टमेव स्वरूपमस्ति। औपगवः इति पदं
कं बोधयति उपगोः अपत्यं पुमान् इति अर्थं बोधयति तर्हि तत्र मध्ये संसर्गः ज्ञायते एव स्वरूपमात्रपरत्वेपि संसर्गः ज्ञायते तर्हि इदं वाक्यं सकण्डार्थं जातम् अत्र लक्षणस्य अतिव्याप्ति अपर्यायशब्दानां संसर्गागोचरप्रमाजनकत्वम् अथवा प्रातिपदिकार्थमात्रपर्यवसायित्वं वा इति उक्तं खलु प्रातिपदिकार्थमात्र औपगवरूपप्रातिपदिकार्थमात्रपर्यवसायित्वे संसृष्टत्वरूपत्वादस्य सकण्डार्थत्वं लक्षणमतिव्याप्तं भवति किञ्च सेनानामका वनं नाम किमिति लक्षणप्रश्नवेलायाम् एकदेशस्थाः वृक्षाः वनम् एकदेशस्थाः गजतुरगपदातयः सेना इति लक्षणमुच्यते अस्माभिः तत्र सेना वनम् इत्यादयः शब्दाः संसृष्टार्थबोधकाः एव तत्रापि अत्र इदं संसृष्टार्थबोधकपदस्य उदाहरणम् औपगवपदं प्रदर्शितं पुनः सेना वनम् इत्यादि पदप्रदर्शनं तावत् औपगवपदं यौगिकं सेना वनम् इत्यादि पदं रूढं तस्मात् भेदः व्यासतीर्थैः चर्वितचर्वणं न कृतमस्ति पूर्वोक्तं यौगिकम् उदाहरणम् इदानीम् उच्यमानं तु रूढम् उदाहरणम् इति कृत्वा भेदः अस्ति तस्मात् सेना वनम् इत्यादि लक्षणप्रतिपादकेष्वपि वाक्येषु सकण्डार्थेषु अद्वैतीनाम् अलक्ष्येषु लक्षणमागतं प्रातिपदिकार्थमात्रपर्यवसायित्वं वा इति लक्षणम् आगतम् इति कृत्वा तत्रापि अतिव्याप्ति अन्ततो गत्वा एकं महत्तरम् आयुधं प्रक्षेपं कुर्वन्ति व्यासतीर्थाः इतरत्र मास्तु प्रश्नः इतरत्र मास्तु भवता यत् स्वीकृतं सत्यं ज्ञानम् अनन्तं ब्रह्म इति वाक्यं तत्रैव आगच्छामि सत्यज्ञानम् अनन्तं ब्रह्म इति वाक्यात् सत्यत्वं ज्ञानत्वम् अनन्तत्वम् इति ये पदार्थाः ज्ञायन्ते तेषां पदार्थानां प्रवृत्तिनिमित्तम् इति भवति सत्यत्वं ज्ञानत्वम् अनन्तत्वम् इत्येव प्रवृत्तिनिमित्तं तत्र शब्दानां तेषां प्रवृत्तिनिमित्तानां भेदः अस्ति वा नास्ति वा भेदः नास्ति इत्युक्ते अपर्यायशब्दानां संसर्गागोचरप्रमाजनकत्वम् इति वक्तुं न शक्यते अपर्यायत्वांशः नागच्छति तर्हि भेदः अस्ति इति वक्तव्यं तदपि वक्तुं न शक्यते कुतः इत्युक्ते शुद्धब्रह्मात्मकत्वं सत्यत्वादीनाम् अङ्गीकृतं यथा नैयायिकैः द्रव्यगुणकर्मसु त्रिषु जातिः इति उच्यते जातिः समवायसम्बन्धेन अस्ति इति वदन्ति परन्तु अभावः सन् जातौ जातिर्नास्ति परन्तु प्रतीतिः कथमस्ति जातिः सति अभावः सन् समवायः सन् इति प्रतीतिरस्ति समवाये जातिर्नास्ति अभावे जातिर्नास्ति सत्ता जातिर्नास्ति जातोऽपि जातिर्नास्ति परन्तु प्रतीतयः वर्तन्ते सत्त्वप्रकारकप्रतीतिविषयत्वं वर्तते तेषामपि तर्हि कथमिदम् उपाद्यते इत्युक्ते सत्त्वं स्वरूपभूतम् इत्युच्यते यथा तद्वत् अत्रापि सत्यत्वं ज्ञानत्वम् अनन्तत्वं सर्वं ब्रह्मात्मकम् इति उच्यते तर्हि ब्रह्मात्मकं चेत् प्रवृत्तिनिमित्तानां भेदः कथं वक्तुं शक्यते यदि भवानेव भेदः नास्ति इति वदति चेदपि अस्माकं सौकर्यमेव भेदः अस्ति इति प्रतिपादयितुम् इच्छति चेदपि भवता प्रतिपादयितुं न शक्यते कुतः ब्रह्मात्मकत्वात् सर्वेषामपि ऐक्यमागच्छति तदात्मकत्वे कथं भेदः मत्कृते एव मम भेदः वक्तुं न शक्यते तस्मात् तदात्मकत्वात् तेषां भेदः नास्ति इति कृत्वा प्रवृत्तिनिमित्तभेदो नास्ति इति आगतं तत्र प्रवृत्तिनिमित्तभेदः शबलब्रह्मणि अस्ति शबलब्रह्मणि सत्यत्वज्ञानत्वानन्तत्वादीनां भेदं गृहीत्वा शुद्धे ब्रह्मणि लक्षणया प्रतिपादनं क्रियते खलु तस्मात् प्रवृत्तिनिमित्तभेदः अस्ति इति चेत् तर्हि यत्र लक्षणया प्रतिपत्तिर्भवति तत्र प्रवृत्तिनिमित्तं न भवति यथा गङ्गायां घोषः इत्यत्र गङ्गापदेन तीरस्य उपस्थितिर्जायते लक्षणावृत्त्या तर्हि तीरे प्रवृत्तिनिमित्तं गङ्गापदप्रवृत्तिनिमित्तं गङ्गात्वं नास्ति लक्ष्यभूते पदार्थे प्रवृत्तिनिमित्तं न भवति तद्वत् शुद्धे ब्रह्मणि शबलब्रह्मणि प्रवृत्तिनिमित्तभेदं स्वीकृत्य शुद्धब्रह्मणः लक्षणावृत्त्या बोधः इत्युच्यते चेत् तत्र ब्रह्मणि शुद्धब्रह्मणि सत्यत्वज्ञानत्वानन्तत्वादीनां वृत्तित्वमेव न स्यात् इत्यापत्ति इदं तस्य महत्तरम् अनिष्टं जनयति कुतः इत्युक्ते इदं प्रकरणं ब्रह्मप्रकरणम् इति स्वीकृत्य सत्यत्वज्ञानत्वानन्तत्वादीनां ब्रह्मनिष्ठत्वं ब्रह्मात्मकत्वं निष्ठत्वं न ब्रह्मात्मकत्वं स्वीकृतं यदि एवम् उक्तं चेत् तर्हि तस्य इदमेव न सिद्ध्यति इति कृत्वा अखण्डार्थत्वं नाम किमित्येव लक्षणं विवरयितुं न शक्यते इति
अखण्डार्थलक्षणस्य भङ्गः प्रदर्शितः व्यासतीर्थैः। श्रीकृष्णार्पणमस्तु। ಬಾಲಾಜಿ ಲೌಕಿಕ ಅಧ್ಯಯನದ ಜೊತೆಗೆ ಮಧ್ವಗ್ರಂಥಗಳ, ಅದರಲ್ಲಿಯೂ ಉತ್ಕೃಷ್ಟ ಗ್ರಂಥಗಳ ಅತ್ಯಂತ ಕಠಿಣವಾದ ವಿಚಾರವನ್ನು ಅತ್ಯಂತ ಸ್ಪಷ್ಟವಾಗಿ ಪ್ರಾಕೃತ ಭಾಷೆಯಲ್ಲಿ ಅಲ್ಲ, ಸಂಸ್ಕೃತ ಭಾಷೆಯಲ್ಲಿಯೇ ಅನುವಾದವನ್ನು ಮಾಡುವಷ್ಟು ನಿಪುಣ ಪರಿಶ್ರಮಿ ಅಂತಹ ಬಾಲಾಜಿಗೆ ಗುರುಗಳು ವಿಶೇಷವಾಗಿ ಅನುಗ್ರಹವನ್ನು ಮಾಡಲಿ ಎಂಬುದಾಗಿ ಪ್ರಾರ್ಥನೆಯನ್ನು ಮಾಡ್ತಾ ಇಲ್ಲಿಗೆ ಅನುವಾದ ಕಾರ್ಯಕ್ರಮ ಸಮಾಪ್ತಿಯಾಯಿತು. ಇನ್ನು ಮುಂದೆ ಅನೇಕ ವಿದ್ವಾಂಸರಿಂದ ಪ್ರವಚನ ಕಾರ್ಯಕ್ರಮ ಪ್ರಾರಂಭವಾಗುತ್ತೆ. ಮೊದಲಿಗೆ ಪಂಡಿತರಾದ ನಮ್ಮ ಜಯತೀರ್ಥ ವಿದ್ಯಾಪೀಠದಲ್ಲಿ ಅಧ್ಯಯನವನ್ನು ಮಾಡಿ ಶ್ರೀಪಾದಂಗಳವರಲ್ಲಿ ಅಧ್ಯಯನ ಮಾಡಿದ ಪಗಡಾಲ್ ಜಯತೀರ್ಥಾಚಾರ್ಯರಲ್ಲಿ ಅನೇಕ ಗ್ರಂಥಗಳನ್ನು ಅಧ್ಯಯನವನ್ನು ಮಾಡಿ ನಂತರದಲ್ಲಿ ಶ್ರೀಪಾದಂಗಳವರ ಅಂತ್ಯವಾಸಿಯಾಗಿ ಶ್ರೀಪಾದಂಗಳವರ ಹತ್ತಿರ ಸುಧಾಪಾಠವನ್ನು ಅಧ್ಯಯನವನ್ನು ಮಾಡಿ ಪ್ರಸಕ್ತ ಶ್ರೀರಂಗ ಕ್ಷೇತ್ರದಲ್ಲಿ ಇದ್ದು ಶ್ರೀಮಠದ ಜವಾಬ್ದಾರಿಯ ಜೊತೆಗೆ ಅನೇಕ ಪಾಠ ಪ್ರವಚನಗಳನ್ನು ಮಾಡ್ತಾ ಇರುವಂತಹ ಸತ್ಯಾಧಿರಾಜಾಚಾರ್ಯರು ಒಂದು 10 ನಿಮಿಷಗಳ ಕಾಲ ಪ್ರವಚನವನ್ನು ಮಾಡಬೇಕು ಅಂತ ನಾನು ಕೇಳಿಕೊಳ್ತೇನೆ.